श्रीसुब्रह्मण्यकवासं नारद उवाच देवेश चरोतुमिच्छामि ब्राह्मणवकीसतत्त्वः सुब्रह्मण्यस्य कवासं कृपाय वक्तुमर्हसि। ब्रह्मवास महर्षे चरुणमध्यवघ्यं बहुना किं दवनका मन्त्रचसा कोटिसाः सन्ति साम्बु विष्णवदि देवताः सहस्रनामं कोटिचसः ह्यङ्गन्य स च कोटिसाः उपमन्द्रस्तवनकेश कोटिसाः सन्ति नरत। मालमन्त्रः कोटिस च सा ह्यूचवा मेधा फलप्रताः कुमारकवसं दिव्यं भुक्तिमुक्तिफलप्रदं सर्वसम्पत्कारं श्रीमद्वज्वर समन्दविद्रं सर्वात्मके शम्भुपुत्रे मतिरस्यत्र किं तवा तन्योऽसि कृतगुल्योऽसि भक्तो सिद्धं महामदे यस्येतं स राजं जन्म यति वा स्कन्द एव स तेनैव लभ्यते सहत्कवासं शङ्करदितं ऋषि च छन्दो देव दच सा कार्यः पूर्वदेव स ध्यानं तु ते प्रवक्ष्यामि येन स्वामी मयोपवेत ओङ्काररूपिणं देव सर्वदेवात्मकं प्रभुं देवसेनपतिं सा आन्ध्रं ब्रह्मविष्णुमि दागम भक्तप्रियं भक्तिकाम्यं भक्तनामार्तिपञ्चनं भवानी प्रियपुत्रं स महाभैरनभैरकं शङ्करं सर्वलोकनं शङ्करात्मनमव्यां सर्वसम्पत्प्रदं वीरं सर्वलोकैकपूजितम् एवं ह्यद्वमहासेनं कवासं वज्र पञ्चराम पतेन्नित्यं प्रयत्नेन त्रिकालं स्तुतिसंयुगः सत्यजनप्रदं दिव्यं सर्वमङ्गलदायकम् अस्य श्रीसुब्रह्मण्य कवासस्तोत्रमहामन्त्रस्य परब्रह्मऋषिः देवी गायत्री चण्डा प्रसन्नज्ञानसुब्रह्मण्यो देवता ॐ बीजं श्रीं शक्तिं सौं कीलकं प्रसन्नजन सुब्रह्मण्यं प्रसादे सन्तर्ते जाबे प्रभवः करन्यासः। श्री सुब्रह्मण्याय अंगुष्ठाभ्यां नमः। शक्तिधाराय दर्जनीभ्यां नमः। षण्मुखाय मध्यमभ्यं नमः। शन्त्रिसाधकोन संस्थितय अनामिकाभ्यां नमः। सर्वतोमुखाय कनिष्ठिकाभ्यां नमः। तारकण्टकाय करतलगर पुष्पां नमः। एवं हृदयान्निन्यासः पुरभ्रुवस्वरोमयिति दिग्बन्धः ध्यानं शत्वकटं चिगीवाहनं तृणायनं चित्रमपरलङ्कृतं शक्तिं व्रजमायीं त्रिशूं लामाभयं केतम तनुच चक्रगं पसम कुकुदमङ्गगुसां चवरदं तोर्बिद्दितनं सदा दयामीप्सिद सिताये शिवसुदं स्कन्दं सुरराधितं द्विषत्भुजं षण्मुखमम्बिकासुदं कुमारमदित्यस समाना तेजसं वन्दे मयूरासनमग्रिसम्भवं सेनामध्याहमाभीष्टसिद्ध्यादे गङ्गेयं वह्निनगररपं सरावणजनितं ज्ञानमुक्तिं कुमारं ब्रह्मोसाहनमरेत्यं कुहुमासलसूदं रूतत् राजेत स्वरूपं जैनन्यं तराकगणं सकलभयहरं कार्तिकेयं षडस्यं सुब्रह्मण्यं मयूरध्वजरातसहितं देवदेवं नमामि। कनककुण्डलमण्डितशानमुगमं वाजराजजीविराजितलोमानं निशिदासस्रसा रसानतारणं सरवणोद्भवमीसा सुदं भजे लमत्यति पञ्चभूषा कवचम् सुब्रह्मण्यः चिराः बहुचिक्रं बाडु चिवत्मजः चिवाह बातुललादमे भ्रूमैथ्यं कौञ्चधरणः प्रुवो बाधुकुमारो मे नेत्रे बाधु त्रिनेत्रकः पयात गौरीसूदः चरोदे काण्डयुग्माहरात्मजः दक्षिणसपूतधरं प्राणरूपीं महेचवरः सर्वदेवज्ञः पातु जिह्नं सरस्वतव्रतः तन्दनरक्षातु देवेश तुल्युक्मां शिवध्मजः देवसेनपतिः पृथु सुभुकं चतुर्जसूदः पर्वतीनन्दन बहु
द्वावेष्टौ मम सर्वथा शानमुख मे मुगमबाडु सर्वदेवसि कमनिः सिंहगर्भपहान्त मे क्रुवं वतु सनातनः तारकासुरसंहन्दा कान्तं दुष्टान्धको वि सुभुजो मे पुजो पटु स्कन्दमग्रिसुधो मम सत्युक्त्मा कुहाः बहुकरो मे बडु भवानः करङ्गुलीः श्रीगरौ स्यात् सुररक्षणदीक्षितः वक्षस्थानं हासेन तारकासुरसुतानः कुच्छिम्बादु सदा देवाः सुब्रह्मण्यः सुरेचवरः उदारं वधुराक्षसोः नापिं च विचवपालकः लोके साह बडु पृष्ठं मे कदीम्बादु दाराधरः कुक्षां जितेन्द्रियः बाडु च नं बादु प्रजापतिः अन्ताद्वाय महादेव उरुयुक्मं सदा मम सर्वबुधे च वरः पातु जनुयुक्मा मगबहाः जङ्गे मे विच वबुक्पादु कुलफौ पतु सनातनः वल्ली च वरः पतु मा मणिबन्धो महाबलः बडुवल्लीपतिः बदौ पदपृष्ठं महाप्रभुः पाठाङ्गुली श्रीकारो मे इन्द्रियाणि सुरे च वरः द्वासम महीपतिः बतुरोमकूपमस्तु साङ्गरीः शनमधुराः सदा भर्तु सर्वदास हरप्रियाः कार्तिकेयस्तु शुक्लं मे रक्तं च रावणोद्भवः वासमवाकी च वरः बहुनाथं मे व्यत्कुमारगः पूर्वस्वं जेननीरमं वतु जगाति च वरः अग्रेयमग्रे देवचरस्य क्रतुरूपी परदूपरः दक्षिणास्य मुग्ररूपः सर्वप्रभाविनाशनाः कङ्कतारीस नैऋत्यं सर्वाक्षोणीय मकः पचसि मास्यं श्री सदा जलाधरो जितेन्द्रियः वायव्यं प्राणरूपोख्यां महसेनो महाबलः उत्तरस्यं स्ति सदा नीतिकार्तं स बडु माम साम्बुपुत्र सदा भातु तिचरी सन्यं महाद्युतिः ऊर्ध्वां ब्रह्मपति पातु चतुर्मुखनिषेविदाः अधस्तद पातु विचा पद्मा सदा ब्रह्माण्ड पृदपरः मध्यं भातु महासेनाः सुरसंहार कृत्सदा अहङ्गार रामामुनो प्रतिमस्कन्दः बडु सदा मम द्वितीय गङ्गातीरनिवासी ममतिया मे सतस्त मध्याय मे सुरचेष्टस्तुतिये शटुसम्भवः दिनन्दे लोकनाथो मम पूर्वरात्रं पुरारिजः अर्त्रात्रे महायोगी निशान्दे कालरूपतरुतः मृत्युञ्जयः सर्वकालमन्तस्तु चिगिवाहनः बहिः स्थितिं च स्थितरः वतु मम योगी पूजिताः सर्वत्र मम सदा बडुयोग विद्यानिरञ्जनः बडु मां पञ्चभूतेभ्यः पञ्चभूतत मगस्तदा दिष्टमग्रिपुः भातु कचन्तं सुरसुतानः विसा कोश्व्याचायनं मम निशनं तु सुरे च वरः मार्के मे नीलकन्दचसा सायी लादुकेर्षु नायकः अरण्यदेशे दुर्गे सपयं दद्यात् अप्पायपः वर्यं पुत्रपताः बडुपुत्रा रक्षात् हरात्मजः वसुटं रक्षेन्महातेज दानं धनपतिर्मम राजराजर्चिताः पतु ह्यस्वदेहं महापालः जीवनं बाधुसुरवेशो महामणिबभूषणः सूर्योदये तु मम सर्वो ह्यच विज्ञाद्य च स तारकः मेषाद्य रसय चैव प्रभवद्य च सा वत्सरः अयने द्वे शत्रुतावो मसच चैत्रमुखस्तदा शुक्लकृष्णौ दता पक्षेला दीदायः प्रति पन्मुखः अहोरात्रे संयमति मुहूर्त कदिकस्तदा कलाः कष्टदाय च सैवये सन्ये कालफेटकः ते सर्वे गुणसम्पन्नः सन्तु सौम्यस्थानदज्ञाय ये पक्षिणो महागुराः उराकाः गुरातृष्ट्याः उलुकाः काकासङ्गचसा चयेन गङ्गातिसंज्ञाः सुखचसा सारिका च शैवकूत्रः गङ्गाभयनायकः ते सर्वे स्कन्ददेवस्य कङ्कजलेन खण्डिताः च दासो विलायं यां तु
पिन्नापक्षपाय दुराः ये द्रव्यहरिण च सैव ये स हिंसपारा द्विषः ये प्रत्युहकरारमर्त्य दुष्टमर्त्य दुरसयः दुष्टभूपालसन्दोह ये बुबरकरः सदा कार्यविग्रहकरा ये स ये कला दुष्पुत्तया ये स मायावीनाः गृराः सर्वत्रव्यापहरिणः ये साभि दुष्टकर्मणो म्लेच्छा च सा यवनदायः नित्यं चित्रकार ये स यस्माद् बटकारः पारे दानवा ये महादयत्यः बिसासा ये महापालः कस किनिदाकिनिपेद वेदल ब्रह्मरक्षाः अनपावाय कूचमन्द बहेरवद्य ये कामिनी मोहिनी दाता अपस्मराग्रह ये स रक्त मम सुपुजो हि ये सिंगनी गृहि गन्धर्वत् सरसः सिद्ध ये स देवस्य यो न याः जय ये स प्रेतः क्षेत्रपालः ये विनायकसंज्ञाः महामेष महाव्याघ्र महादुर का संज्ञाः महागोवृष सिंहत्या सैन्दव ये महागजः वनराः शुनका ये स वराः वनसरीनः वृकोष्ठकरमर्जराः ये साधिक्षुद्रजन्तवः ओ मण्डे अगता भूतभूतङ्ग ग्रह प्रदायकः ज्वलमलचसा यादितो दुरतमनोति दुःखतः गडामि नानारोगकारये ये स क्षुद्रविद्या महाबलः मन्त्रयन्त्र समुद्भूतः तन्त्रकल्पिता विग्रहः ये स्फोटका महारोगः वदिकाः पौतिका च सा ये सन्निपाद चलेष्मक च सा महातुक करस्ताता ओसतभु महेचवर वैष्णव च सा वैरिण च सा महाज्वरः चतुर्थीकः पक्षी काचस्य मत्साशन मासिका चस्य ये आक संवत्सर दुर्निवार्य ज्वारः परमतरुणः रुक शुष्टक ये महोत्पाद ये जक्रात्स्व प्रातु शकः ये ग्रह कुरागर्तरो वेया बालग्रहदायतः जाति महासिनो ममसा पुजो मनोबुद्धीन्द्रिय पहाः इस्मु स्वोतकचास महाकोराः सरमाममसा डिसंभवः दिवासोरा रत्निसोर ये संदासुस दरुणाः जलजस्थलज च सैव स्थावर जंगमच सा ये विषप्रतः कुत्रिमचसा मन्द्रतान्द्रक्रियाकरः पुं मरानोच धनोन्मूला द्वेषमोहन गरीनः गरुदत्यः पक्षिजात उदपि च सन्दज च सा ये कुदयुक्तकार ये स स्वामी मित्रोहागारचस्य ये क्षेत्रग्रामहरये स बन्धनो भद्र वप्रतः मन्त्र ये विवितकारः ये स पितागरस्तदा ये चोक्त ये ह्यनुक्ता च सा भूपादलन्तरिक्षकः ते सर्वे ये च वपुत्रस्य कवसोत्तराणादिः सहस्रतलयं यन्तु दूरदेव तिरोहिताः फलाचरुतिः युध्यतत्कवसं दिव्यं षण्मुखस्य महात्मनः सर्वसम्पत्प्रदं ऋणं सर्वकार्यार्थसाधनं सर्ववाचयकारं पुण्यं पुत्रबौद्रप्रदायकं रहस्यतिरहस्यं स गुह्यत् गुह्यातरं महत सर्वदेवप्रियाकरणं सर्वानन्दप्रदायकम् अष्टैश्वर्यप्रदं नित्यं सर्वरोगनिवारणम् अनेन सन्तृषु वर्मा नास्ति ब्रह्माण्डकोलाके सत्यं सत्यं पुनः सत्यं चरणपुत्रमहामुने एकावराम जपान नित्यं मुनितुल्यो भविष्यति द्वितीय त्रिवरं यः पतेन्यः गुरुद्यना परायणः एव षण्मुखः सत्यं सर्वदेवात्मगो भावेत् पदादं यो वेदकृत् स्यात् भवकृत्स भवेत् ध्रुवं कोटि संख्यानि वर्मणि ननेन शत्रुसनिः
कल्पवृक्षसमं क्षतिं चिन्तामणिस्मं मुने सकृतपादनमत्रेण महाबपायिः भ्रमुच्यते सप्तावरामपदेद्यस्तु रत्नोपच सिमतिङ्गमुखः मण्डलननिक्रदक्रस्तो मुच्यतेन विसारणं विद्वेषि स भवेदव्याच्यः पदनस्तस्य वैमुने कृत्रिमणि स सर्वाणि नचयन्ति पठनात् ध्रुवं यं यं स यसदे कामतं तमपनोति पुरुषः नित्यं त्रिवरं पदनाथ काण्ड ये चतुर्मण्डलं दासवरं जपन्नित्यं त्रिकालज्ञो भवे नरः इन्द्रसेन्द्रत्वमेदेन ब्राह्मणो ब्रह्मदास भवेत् चक्रवर्तित्वमेदेन सर्वेषां शैव भूप्रदां वज्रसारतमं सैतादकवासं शिवाभशीतं पदादं च ऋणवदां शैव सर्वपापहरं परं गुरुभुजबरो नित्यं कवासं यः पतेदितं मतुः स्थान्यं पुनः सोपन बिबेन मुनि सातम कुमारकवासं चति यः बदेत स्वामी श्रितौ सुकृतपदनमात्रेण स्कन्दसयुज्यमब्रूयत सेनिराग्रिभुः स्कन्दस्तरा राकारिर्गुणप्रियः शनमाधुरो बाहुलेयः कृतिकाप्रियपुत्रकः मयूरवाहन श्रीमन्कुमारः कौञ्चधरणः विशाखः पार्वतीपुत्रः सुब्रह्मण्यो कुहस्तदा शोधासैदानि नामानि चरुणुयत चरवायेत् सदा दास्य भक्ति च मुक्तिश्च करसतिवः सप्स्यः गोमूत्रेण तु पद्मवर्णं भुक्त्वा शनमासतो सहस्रं मूलमन्त्रं स जप्त्वा नियमदं त्रुतः सप्तविंशतिवरं तु नित्यं यः प्रपेदितां वायुवेगमनोवेगेला लपनेनत्र संसायः या एवं वर्षपर्यन्तं पूजयेप्य भक्तिसंयुताः ब्रह्मलोकं स वैकुण्ठं च कैलासं समवप्स्याति दस्मातानेन सत्रसं कवसं भुवि दुर्लभं यस्य कस्य न वाक्तव्यं सर्वदा मुनिसतं पदानिध्यं स भूतात्मा सर्वसिद्धिं वाप्स्यति सुब्रह्मण्य सयुज्यं सत्यं स लभते ध्रुवम् इति श्रीस्कन्दपुराणे श्रीसुब्रह्मण्यकवासं सम्पूर्णम्।